ॐ गङ्गादेव्यै नमः। गङ्गालहरी समृद्धम् सौभाग्यम् सकलवसुधायाः किमपि तन् महेश्वर्यम् लीला जनित जगतः खण्डपरशो श्रुतीनाम् सर्वस्वम् सुकृतमथमूर्तम् सुमनसाम् सुधा सौन्दर्यम् ते सलिलमशिवन्नः शमयतु दरिद्राणाम् दैन्यम् दुरितमथ दुर्वासनहिताम् द्रुतम् दूरीकुर्वन् सकृदपि गतो दृष्टिसरणिः अभिद्रागा विद्याद्रुमदलनदीक्षा गुरुरिह प्रवाहस्ते वाराम् श्रियमयमपाराम् दिशतु नः। उदञ्चन्मात्सर्यस्फुटकपटहेरम् भजननि कटाक्षव्याक्षेप क्षणजनित संक्षोभनिवहा भवन्तु त्वम् गन्तो हर शिरसि गङ्गाः पुनरमि तरङ्गा प्रोत्तुङ्गा दुरितभरभङ्गाय भजताम् स्मृतिम् याता पुंसामकृतसुकृतानामपि च या हरन्त्यन्तस्तन्द्राम् तिमिरमिव चन्द्राम् सुशरणिः इयम् सा ते मूर्तिः सकलसुरसंसेव्य सलिला ममान्तः सन्तापम् त्रिविधमथ तापम् च हरताम् तवालम्बादम्ब स्फुरदलघुगर्भेण सहसा मया सर्वे वाग्या सरणिमथ नीतः सुरगणा इदानीमौदास्यम् यदि भजसि भागीरथि तदा निराधारो हारो दिमि कथय केशामिह पुरः अपि प्राज्यम् राज्यम् तृणमिव परित्यज्य सहसा विलोलद्वानीरम् तव जननि तीरम् श्रितवताम् सुधातः स्वादीयः सलिलमिदमाकृति पिबताम् जनानामानन्दः परिहसति निर्वाणपदवीम् प्रभाते स्नान्तीनाम् नृपतिरमणीनाम् कुचतटीम् गतो यावन्मातर्मिलति तव तोयैर्मृगमदः मृगास्तावद्वै मानिकशतसहस्रैः परिवृता विशन्ति स्वच्छन्दम् विमलवपुषो नन्दनवनम् स्मृतम् सद्यः स्वान्तम् विरचयति शान्तम् सकृदपि प्रगीतम् यत्पापम् झटिति भवतापम् च हरति इदम् तद्गङ्गेति श्रवणरमणीयम् खलु पदम् मम प्राणप्रान्ते वदनकमलान्तर्विलसतु यदन्तः खेलन्तो बहुलतर सन्तोषभरिता न काका नाकाधीश्वर नगर साकाङ्क्ष मनसः निवासाल्लोकानाम् जनिमरण शोकापहरणम् तदेतत्ते तीरम् श्रमशमनधीरम् भवतु नः न यत् साक्षाद्वेदैरपि गलितभेदैरवसितम् न यस्मिन् जीवानाम् प्रसरति मनोवागवसरः निराकारम् नित्यम् निजमहिम निर्वासिततमो विशुद्धम् यत्तत्त्वम् सुरतटिनि तत्त्वम् न विषयः। महादानैर्ध्यानैर्बहुविधवितानैरपि चयन् न लभ्यम् घोराभिः सुविमलतपोराशिभिरपि अचिन्त्यम् तद्विष्णो पदमखिल साधारणतया ददाना केनासि त्वमिह तुलनीया कथयनः। नृणामीक्षामात्रादपि परिहरन्त्या भवभयम् शिवायास्ते मूर्ते क इह बहुमानम् निगदतु अमर्षम् म्लानायः परममनुरोधम् गिरिभुवो विहाय श्रीकण्ठः शिरसि नियतम् धारयति याम् विनिन्द्यान्युन्मत्तैरपि च परिहार्याणि पतितैरवाच्यानि व्रात्यैः सपुलकमपास्यानि पिशुनैः हरन्ति लोकानामनवरममेनांसि कियताम् कदाप्यश्रान्ता त्वम् जगति पुनरेका विजयसे स्खलन्ति स्वर्लोकादवनितलशोकापहितये जटाजूटग्रन्थौ यदसि विनिबद्धा पुरभिदा अये निर्लोभानामपि मनसि लोभम् जनयताम् गुणानामेवायम् तव जननि दोषः परिणतः जडानन्दान् पङ्गुन् प्रकृतिबधिरानुक्तिविकलान् ग्रहग्रस्तानस्ताखिल दुरित निस्तार शरणी निलिम्पैर्निर्मुक्तानपि च निरयान्तर्निपततो नरानम् त्रातुम् त्वमिह परमम् भेषजमसि स्वभावस्वच्छानाम् सहज शिशिराणामयमपा मपारस्ते मातर्जयति महिमा कोऽपि जगति मुदायम् गायन्ति द्युतलमनवद्यद्युतिभृतः समासाद्याद्यापि स्फुटपुलकसान्द्रा सगरजा कृतक्षुद्राघौघानथ झटिति सन्ताप्तमनसः समुद्धर्तुम् सन्ति त्रिभुवनतले तीर्थमिवः अपि प्रायश्चित्त प्रसरण पथातीत चरितान् नरानूरीकर्तुम् त्वमिव जननि त्वम् विजयसे विधानम् धर्माणाम् किमपि च विधानम् नवमुदाम् प्रधानम् तीर्थानाममल परिधानम् त्रिजगतः समाधानम् बुद्धेरथ खलु तिरोधानमधियाम् श्रियामाधानम् नः परिहरतु तापम् तव वपुः पुरोधावम् धावम् द्रविणमदिराभूर्णितदृशाम् महीपानाम् नाना तरुणतर खेदस्य नियतम् ममैवायम् मन्तुः स्वहित शतहन्तुर्जडधियो वियोगस्ते मातर्यदिह करुणातः क्षणमपि मरुल्लीलालोलल्लहरिलुलिताम्भोजपटल स्खलत्पांशुभ्रातच्छुरण विसरत् कङ्कुमरुचि सुरस्त्री वक्षोजच्छरदगरुजम् बालजटिलम् जलन्ते जङ्घालम् मम जनन जालम् जरयतु समुत्पत्तिः पद्मा रमण पद पद्मामलनखाम् निवासः कन्दर्प प्रतिभट जटाजूट भवने अथायम् व्यासङ्गो हतपतित निस्तारण विधौ न कस्मादुत्कर्षस्तव जननि जागर्ति जगति नगेभ्यो यान्तीनाम् कथय तटिनीनाम् कथमया पुराणाम् संहर्तुः सुरधुनिकपर्दोधिरुरुहे कया वा श्रीभर्तुः पदकमलमक्षालि सलिलै तुलालेशो यस्याम् तव जननि दीयेत कविभिः विधत्ताम् निःशङ्कम् निरवधि समाधिम् विधिरहो सुखम् शेषेताम् हरिरविरतम् वेत्यतु हरः कृतैः प्रायश्चित्तैरलमथ तपोदानयजनैः सवित्री कामानाम् यदि जगति जागर्ति भवति अनाथ स्नेहार्द्राम् विगलित गतिः पुण्यगतिदाम् पतन् विश्वोद्धर्त्री गद विगलित सिद्ध विषजम् सुधा सिन्धुम् तृष्णाकुलित हृदयो मातरमयम् शिशुः सम्प्राप्तस्त्वामहमिह विदध्या समुचितम्। विलीनो वै वैवस्वत नगर कोलाहल भरो गता दूता दूरं क्वचिदपि परेतान् मृगयितुम् विमानानां व्रातो विदलयति वीथिर्दिविशदाम् तथा ते कल्याणी यदवधिमहि मण्डलमगात् स्फुरत्कामक्रोध प्रबलतर सञ्जात जटिल ज्वलज्ज्वाला जालज्वलित वपुषाम् नः प्रतिदिनम् हरन्ताम् सन्तापम् कमपि मरुदुल्लासिलहरि छटा चञ्चत्पाथः कणसरणयो दिव्यसरितः इदम् हि ब्रह्माण्डम् सकल भुवना भोगभवनम् तरङ्गैर्यस्यान्तर्लुठति परितस्तिन्दुकमिव स एव श्रीकण्ठः प्रवितत जटाजूट जटिलो जलानाम् सङ्घातस्तव जननि तापम् हरतु नः। त्रपन्ते तीर्थानि त्वरितमिह यस्योद्धृतिविधौ करम् कर्णे कुर्वन्त्यपि किल कपालिप्रभृतयः इमम् तम् मामम्ब त्वमियमनुकम्पार्द्रहृदये पुनाना सर्वेषामघमथन दर्पम् दलयसि स्वपाकानाम् व्रातैरमित विचिकित्सा विचलितैर्विमुक्तानामेकम् किल सदनमेनः परिषदाम् अहो मामुद्धर्तुम् जननि घटयन्त्या परिकरम् तव श्लाघाम् कर्तुम् कथमिव समर्थो नरपशुः न कोऽप्येतावन्तम् खलु समयमारभ्य मिलितो यदुद्धारादाराद्भवति जगतो विस्मयभरः इति मामीहान्ते मनसि चिरकालम् स्थितवती मयम् सम्प्राप्तोऽहम् सफलयितुमम्ब प्रणयनः स्ववृत्तिव्यासङ्गो नियतमथ मिथ्या प्रलपनम् कुतर्के स्वभ्यासः सतत परपैशून्यमननम् अपि श्रावम् श्रावम् मम तु पुनरेवम् गुणगणा निते त्वत्को नाम क्षणमपि निरीक्षेत वदनम् विशालाभ्यामाभ्याम् किमिह नयनाभ्याम् खलु फलम् नयाभ्यामालीढा परमरमणीया तव तनुः अयम् हि न्यक्कारो जननि मनुजस्य श्रवणयोर्ययोर्नान्तर्यातस्तव लहरिलीला कलकलः विमानैः स्वच्छन्दम् सुरपुरमयन्ते सुकृतिनः पतन्ति द्राक्पापा जननि नरकान्तः परवशः विभागोऽयम् तस्मिन्न शुभमयमूर्तौ जनपदे न यत्र त्वम् लीलादलितमनुजाशेषकलुषा अपि घ्नन्तो विप्रानविरतमुशन्तो गुरुसती पिबन्तो मैरेयम् पुनरपहरन्तश्च कनकम् विहाय त्वय्यन्ते तनुमतनुदानाध्वरजुषा मुपर्यम् वक्रीडन्त्यखिल सुरसम्भावितपदः अलभ्यम् सौरभ्यम् हरति सततम् यः सुमनसाम् क्षणादेव प्राणानपि विरह सहस्रक्षतभृताम् त्वदीयानाम् लीला चलितलहरीणाम् व्यतिकरात् पुनीते सोऽपि द्रागः पवमानस्त्रिभुवनम् यन्तः सन्त्येके नियतमिह लोकार्थघटकः परे पूतात्मानः कति च परलोकप्रणयिनः सुखम् शेते मातस्तव खलु कृपातः पुनरयम् जगन्नाथः शश्वत्त्वयि विहितलोकद्वयभरः भवत्या हि भ्रात्या धमपतितपाखण्डपरिषत् परित्राणस्नेहः श्लथयितुमशक्यः खलु यथा ममाप्येवम् प्रेमा दुरितनिवहेष्वम्ब जगति स्वभावोऽयम् सर्वैरपि खलु यतो दुष्परिहरः प्रदोषान्तर्नित्यत्पुरमथन लीलोद्धृतजटा तटाभोगप्रेङ्खन् लहरिभुज सन्तान विधुतिः विलक्रोडक्रीडज्जलडमरुटङ्कार सुभग तिरोधत्ताम् तापम् त्रिदश तटिनी ताण्डव विधिः। यदैव त्वय्येवार्पितकुशलचिन्ताभरमिमम् यदि त्वम् मामम्ब त्यजसि समयेऽस्मिन् सुविषमे तदा विश्वासोऽयम् त्रिभुवनतलाधस्तमयते निराधारा चेयम् भवति खलु निर्व्याज करुणा कपर्दादुल्लस्य प्रणयमिलदर्धाङ्गयुवते पुरारे प्रेङ्ख्यन्तो मृदुलतर सीमन्त सरणौ भवान्या सा पत्न्यस्फुरितनयनम् कोमलरुचा करेणोच्छित्तास्ते जननि विजयन्ताम् लहरयः प्रपद्यन्ते लोका कति न भवतीमत्र भवति मुपाधिस्तत्रायम् स्फुरति यदभीष्टम् वितरसि शपे तुभ्यम् मातर्मम तु पुनरात्मा सुरधुनि स्वभावादेव त्वय्यमितमनुरागम् विधितवान् ललाटे या लोकैरिह खलु सलीलम् तिलकिता तमोहन्तुम् धत्ते तरुणतरमार्तण्डतुलनाम् विलुम्पन्ती सद्यो विधिलिखित दुर्वर्णशरणिम् त्वदीया सा मृत्स्ना मम हरतु कृत्स्नामपि शुचम् नरान्मूढास्तत्तज्जनपद समासक्तमनसो हसन्तः सोल्लासम् विकचकुसुमभ्रातमिषतः पुनानः सौरभ्यै सततमलिनो नित्यमलिनान् सखायो नः सन्तु त्रिदशतटिनी तीरतरवः यजन्ते के देवान् कठिनतर सेवास्तदपरे वितानव्यासक्ता यमनियमरक्तः कतिपये अहन्तु त्वन्नाम स्मरणभृतकामस्त्रिपथगे जगज्जालम् जाने जननि तृणजालेन सदृशम् अविश्रान्तम् जन्मावधि सुकृतकर्मार्जनकृताम् सताम् श्रेयः कर्तुम् कतिन कृतिनः सन्ति विबुधाः निरस्तालम्बानामकृत सुकृतानाम् तु भवति विना मुष्मिल्लोके न परमवलोके हितकरम् पयः पीत्वा मातस्तव सपदि यातः सहचरैर्विमूढैः संरन्तुम् क्वचिदपि न विश्रान्तिमगमम् इदानीमुत्सङ्गे मृदुपवन सञ्चार शिशिरे चिरादुन्निद्रम् माम् सदय हृदये स्वापय चिरम् बधानद्रागेव द्रढिमरमणीयम् परिकरम् किरीटे बालेन्दुम् नियमय पुनः पन्नगगणै न कुर्यास्त्वम् हेलामितर साधारण धिया जगन्नाथस्यायम् सुरधुनि समुद्धार समयः शरच्चन्द्र श्वेताम् शशिशकल श्वेतालमुकुटाम् करैकुम्भाम्भोजे वरभय निरासौ विदधति सुधाधाराकाराभरण वसनाम् शुभ्रमकर स्थिताम् त्वाम् ये ध्यायन्त्युदयति न तेषाम् परिभवः दरस्मित समुल्लसद्वदन कान्तिपूरामृतैर्भवज्ज्वलन भर्जितान निशनोर्जयन्ती नरान् चिदेकमय चन्द्रिका चय चमत्कृतीम् तन्वती तनोतु मम शन्तनोः सपदि सन्तनो रङ्गना मन्त्रैर्मीलितमौषधैर्मुकुलितम् त्रस्तम् सुराणाम् गणैः श्रस्तम् सान्द्रसुधा रसैर्विदलितम् गारुत्मतैर्ग्रावभिः वेचेच्छालितकालियाहितपदे स्वर्लोककल्लोलिनी त्वन्तापम् तिरयाधुना मम भव व्याला बलीहात्मनः द्यूते नागेन्द्र कृत्ति प्रमथ गणफणिश्रेणि नन्दीन्दुमुख्यम् सर्वस्वम् हारयित्वा स्वमथ पुरभिदिद्रापणीकर्तु कामे साकूतम् हैमवत्या मृदुलहसितया वीक्षितायास्तवाम्ब साकूतम् हैमवत्या मृदुल हसितया वीक्षितायास्तवाम्ब व्यालो लोल्लासि बलगल् लहरि नट घटी ताण्डवम् नः पुनातु। विभूषितानङ्गरिपोत्तमाङ्गा सद्यः कृतानेकजनार्तिभङ्गा मनोहरोत्तुङ्ग चलत्तरङ्गा गङ्गा ममाङ्गान्यमलीकरोतु। इमाम् पीयूषलहरीम् जगन्नाथेन निर्मिताम् यः पठेत् तस्य सर्वत्र जायन्ते सुखसम्पदः।